श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अथ चतुर्विंशोऽध्यायः மூன்றாவது ஸ்கந்தம் 24வது அத்தியாயம் கபிலதேவர் திரு அவதாரம். மைத்ரேய உவாச்ச நிர்வேதவாதினீமேவம் மனோர்துஹிதரம் முனிः दयालुशालिनीमाह शुक्लाभिव्याहृतं स्मरन्. ऋषिरुवाच माखिदो राजपुत्री तम् आत्मानं प्रत्यनिन्दिते भगवांस्तेऽक्षरो गर्भम् अदूरात् सम्प्रपत्स्यते. धृतव्रतासि भद्रं ते दमेन नियमेन च तपोद्रविणदानैश्च श्रद्धया चेश्वरं भज. सत्त्वयाराधितः शुक्लो वितन्वन्मामकं यशः चेता ते हृदयग्रन्थिम् औद्धर्यो ब्रह्मभावनः. मैत्रेय उवाच देवहूत्यपि सन्देशं गौरवेण प्रजापतेः सम्यक् श्रद्धाय पुरुषं कूटस्थम् अभजद्गुरुं. तस्यां बहुतिते काले भगवान् मधुसूदनः कार्दमं वीर्यमापन्नो जज्ञे अग्निरिव दारुणी. अवादयंस्तदा व्योम्नि वादित्राणि घनाघनाः गायन्ति तं स्म गन्धर्वा नृत्यन्ति अप्सरसो मुदा. पेतुः सुमनसो दिव्याः केचरैरपवर्जिताः प्रसेदुश्च दिशः सर्वा अम्भांसि च मनांसि च. तत्कर्दमाश्रमपदं सरस्वत्या परिश्रितं स्वयंभूसाहं ऋषिभिर्मरीच्यादिभिरप्ययात्. भगवन्तं परं ब्रह्म सत्त्वेनांशेन शत्रुहन् तत्त्वसंज्ञानविज्ञप्त्यै जातं विद्वानजस्वराट्. सभाजयन् विशुद्धेन चेतसा तच्चिकीर्षितं प्रहृष्यमानैरसुभिः कर्दमं चेदम् अभ्यधात्. ब्रह्मोवाच त्वया मे पचितिस्तात कल्पिता निर्व्यलीकतः यन्मे संजगृहे वाक्यं भवान् मानदमानयन्. एतावत्येव शुश्रूषा कार्या पितरिपुत्रकैः बाढमित्यनुमन्येत गौरवेण गुरोर्वचः. इमा दुहितरः सभ्यः तव वत्स सुमध्यमाः सर्गमेतं प्रभावैश्वैर्ब्रह्मयिष्यन्त्यनेकदा. अतस्त्वं ऋषिमुख्येभ्यो यथाशीलं यथा रुचि आत्मजाः परिदेह्यद्य विस्तृणीहि यशो भुवि. वेदाहमाद्यं पुरुषम् अवतीर्णं स्वमायया भूतानां शेवधिं देहं बिभ्राणं कपिलं मुने. ज्ञानविज्ञानयोगेन कर्मणाम् उद्धरन् जटाः हिरण्यकेशः पद्माक्षः पद्ममुत्रापदाम्बुजः. एष मानविते गर्भं प्रविष्टः कैटभार्दनः अविद्यासंशयग्रन्थिं छित्त्वा गां विचरिष्यति. अयं सिद्धगणाधीशः साङ्ख्याचार्यैः सुसम्मतः लोके कपिल इत्याख्यां गन्धाते कीर्तिवर्धनः. मैत्रेय उवाच
तौ आश्वास्य जगत्स्रष्टा कुमारैः सह नारदः हंसो हंसेन यानेन त्रिधाम परमं ययौ गते शतद्रुतौ क्षत्तः कर्दमस्तेन चोदितः यतोदितं स्वदुहितॄः प्राधात् विश्वसृजां ततः मरीचये कलां प्रादात् अनसूयामथात्रये श्रद्धाम् अङ्गिरसे यच्छत् पुलस्त्यायः विर्भुवम् पुलहाय गतिं युक्तां क्रतवे चक्रियां सतीं ख्यातिं च भृगवे यच्छद्वसिष्ठायाप्यरुन्धतीम् अथर्वणे तदाच्छान्तिं यया यज्ञो वितन्यते विप्रर्षभान् कृतोद्वाहान् सदारान् समलालयत् ततस्तऋषयः क्षत्तः कृतदारानिमन्त्र्य प्रातिष्ठन्नन्दिमापन्ना स्वं स्वमाश्रममण्डलम् स चावतीर्णं त्रियुगम् आज्ञाय विभुदर्षभं विविक्त उपसङ्गम्य प्रणम्य समभाषत अहो पापच्यमानानां निरये स्वैरमङ्गलैः कालेन भूयसा नूनं प्रसीदन्तीह देवताः बहुजन्मविपक्वेन सम्यक् योगसमाधिना द्रष्टुं यदन्ते यतयः शून्यागारेषु यत्पदम् स एव भगवान् अद्य हेलनं न गणय्यनः गृहेषु जातो ग्राम्याणां यस्मानां पक्षपोषणः स्वीयं वाक्यं ऋतं कर्तुम् अवतीर्णोऽसि मे गृहे चिकीर्षुर्भगवान् ज्ञानं भक्तानां मानवर्धनः तान्येव तेभिरूपाणि भगवंस्तव यानि यानि च रोचन्ते स्वजनानामरूपिणः त्वां सूरिभिस्तत्त्वबुभुत्सयाद्धा सदाभिवादार्हणपादपीठम् ऐश्वर्यवैराग्ययशो बबोध वीर्यश्रिया पूर्तमहं प्रपद्ये परं प्रधानं पुरुषं महान्तं कालं कविं त्रिवृतं लोकपालम् आत्मानुभूत्यानुगतप्रपञ्चं स्वच्छन्दशक्तिं कपिलं प्रपद्ये आस्मां बिभृच्छेद्य पतिं प्रजानां त्वयावतीर्णार्न उताप्तकामः परिव्रजत्पदवीमास्थितोऽहं चरिष्ये त्वां हृदि युञ्जन् विशोकः श्रीभगवानुवाच मया प्रोक्तं हि लोकस्य प्रमाणं सत्यलौकिके अथा जनिमया तुभ्यं यदवोचमृतं मुने एतन्मे जन्मलोकेऽस्मिन् मुमुक्षूणां दुराशयात् प्रसङ्ख्यानाय तत्त्वानां सम्मदायात्मदर्शने एष आत्मपथो व्यक्तो नष्टः कालेन भूयसा तं प्रवर्तयितुं देहं इमं विद्धि मया भृतं गच्छ कामं मया पृष्टो मयि सन्न्यस्तकर्मणा जित्वा सुदुर्जयं मृत्युम् अमृतत्वाय मां भज मामात्मानं स्वयं ज्योतिः सर्वभूतगुहाशयम् आत्मन्येवात्मना वीक्ष्य विशोको भयमृच्छसि मात्र आध्यात्मिकीं विद्यां शमनीं सर्वकर्मणां वितरिष्ये यया चासौ भयं चातितरिष्यति
मैत्रेय उवाच एवं समुदितस्तेन कपिलेन प्रजापतिः दक्षिणीकृत्य तं प्रीतो वनमेव जगामः रतं स आस्थितो मौनम् आत्मैकशरणो मुनिः निस्सङ्गो व्यचरत् क्षोणिम् अनग्निरनिकेतनः मनो ब्रह्मणि युञ्जानो यत्तत्सदसदः परं गुणावभासे विकुणः एकभक्त्यानुभाविते निरहङ्कृतिर्निर्ममश्च निर्द्वन्द्वसमदृक् स्वदृक् प्रत्यक्प्रशान्तधीरः प्रशान्तोर्मिरिवोधतिः वासुदेवे भगवति सर्वज्ञे प्रत्यगात्मनि परेण भक्तिभावेन लब्धात्मा मुक्तबन्धनः आत्मानं सर्वभूतेषु भगवन्तम् अवस्थितम् अपश्यत् सर्वभूतानि भगवत्यपि चात्मनि इच्छाद्वेषविहीनेन सर्वत्र समचेतसा भगवद्भक्तियुक्तेन प्राप्ता भागवती गतिः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे कपिलोपाख्याने चतुर्विंशोऽध्यायः। हरे नमः हरे नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द।